अस्य श्री सूर्य सहस्रनाम स्तोत्रस्य वेद व्यास ऋषि अनुष्टुप छन्दः सविता देवता अभिष्ट सिद्ध्यर्थे जपे विनियोगः। अथ स्तोत्रम्। ओम विश्व विद विश्व जितकर्ता विश्वात्मा विश्वतो मुखः विश्वेश्वरो विश्वयो निर्नियतात्मा जितेन्द्रियः कालाशय कालकर्ता कालः कालनाशनः महायोगी महासिद्धिर् महात्मा सुमहाबलः प्रभुर्विभुर्भूतनाथो भूतात्मा भुवनेश्वरः भूतभव्यो भावितात्मा भूतान्तःकरणं शिवः शरण्यः कमलानन्दो नन्दनो नन्दवर्धनः वरेण्यो वरदो योगी सुसंयुक्तः प्रकाशकः प्राप्तयानः परप्राणः पूतात्मा प्रयतः प्रियः नयः सहस्रपात्साधुर्दिव्यकुण्डलमण्डितः अव्यङ्गधारी धीरात्मा सविता वायुवाहनः समाहितमतिर्दाता विधाता कृतमङ्गलः कपर्दी कल्पपाद्रुद्रः सुमना धर्मवत्सलः समायुक्तो विमुक्तात्मा कृतात्मा कृतिनां वरः अविचिन्त्य वपुश्रेष्ठो महायोगी महेश्वरः कान्तः कामारिरादित्यो नियतात्मा निराकुलः कामः कारुणिकः कर्ता कमलाकरबोधनः सप्त सप्तिरचिन्त्यात्मा महाकारुणिकोत्तमः संजीवनो जीवनाथो जयो जीवो जगत्पतिः अयुक्तो विश्वनिलयः संविभागी वृषध्वजः वृषाकपिः कल्पकर्ता कल्पान्तःकरणो रविः एकचक्ररथो मौनी सुरथो रथिनां वरः सक्रोधनो रश्मिमाली तेजो राशिर्विभावसुः दिव्यकृद्दिनकृद्देवो देवदेवो दिवस्पतिः दीननाथो हरो होता दिव्यबाहुर्दिवाकरः यज्ञो यज्ञपतिः पूषा स्वर्णरेतः परावरः परापरज्ञस्तरणी रंशुमाली मनोहरः प्राज्ञ प्राज्ञपतिः सूर्य सविता विष्णुरंशुमान् सदा गतिर्गन्धवहो विहितो विधिराशुगः पतङ्ग पदगस्थानुर्विहङ्गो विहगो वरः हर्यश्वो हरिताश्वश्च हरिदश्वो जगत्प्रियः त्रयम्बकः सर्वदमनो भावितात्माभिषग्वरः आलोककृल्लोकनाथो लोकालोकनमस्कृतः कालः कल्पान्तको वह्निः स्तपनः सम्प्रतापनः विरोचनो विरूपाक्षः सहस्राक्षः पुरन्दरः सहस्ररश्मिर्मिहिरो विविधाम्बरभूषणः खगप्रतर्दनो धन्यो हयगो वाग्विशारदः श्रीमान् शिशिरो वाग्मी श्रीपतिः श्रीनिकेतनः श्रीकण्ठः श्रीधरः श्रीमान् श्रीनिवासो वसुप्रदः कामचारी महामायो महोग्रो विदितामयः तीर्थक्रियावान् सुनयो विभक्तो भक्तवत्सलः कीर्तिः कीर्तिकरो नित्यः कुण्डली कवचीरथी हिरण्यरेता सप्ताश्व प्रयतात्मा परन्तपः बुद्धिमानमरश्रेष्ठो रोचिष्णुः पाकशासनः समुद्रोधनदोधाता मान्धाता कश्मलापः तमोग्नोध्वान्तः वह्निर्होतान्तः कर्णो गुहः पशुमान् प्रयतानन्दो भूतेशः श्रीमताम्बरः नित्योदितो नित्यरथः सुरेशः सुरपूजितः अजितो विजितो जेता जङ्गमस्थावरात्मकः जीवानन्दो नित्यगामी विजेता विजयप्रदः पर्जन्योऽग्निस्थितिस्थेयस्थविरोत्थ निरञ्जनः प्रद्योतनो रथारूढः सर्वलोकप्रकाशकः ध्रुवो मेषी महावीर्यो हंसः संसारतारकः सृष्टिकर्ता क्रिया हेतुर्मार्तण्डो मरुताम्पतिः मरुत्वान्दहनस्त्वष्टा भगो भर्गोर्यमा कपिः वरुणेशो जगन्नाथ कृतकृत्यः सुलोचनः विवस्वान् भानुमान् कार्यः कारणस्तेजसाम् निधिः असङ्गगामी तिग्मांशुर्धर्मांशुर्दीप्तिदीदितिः सहस्रदीदितिर्ब्रह्मः सहस्रांशुर्दिवाकरः गभस्तिमान् दीदितिमान् श्रग्वी मणिकुलद्युतिः भास्करः सुरकार्यज्ञः सर्वज्ञस्तीक्ष्णदीदितिः सुरज्येष्ठः सुरपतिर्बहुद्यो वचसाम् पतिः तेजो निधिर्बृहत्तेजा बृहत्कीर्तिर्बृहस्पतिः अहिमानुर्जितो धीमान् अमुक्तः कीर्तिवर्धनः महावैद्यो गणपतिर्धनेशो गणनायकः तीव्रप्रतापनस्तापि तापनो विश्वतापनः कार्तस्वरो ऋषिकेश पद्मानन्दोऽतिनन्दितः पद्मनाभो मृताहारस्थितिमान् केतुमान्नभः अनाद्यन्तोचितो विश्वो विश्वामित्रो घृणिर्विराट् आमुक्तकवचो वाग्मी कञ्चुकी विश्वभावनः अनिमित्तगतिश्रेष्ठः शरण्यः सर्वतोमुखः विगाही वेणुरसः समायुक्तः समाक्रतुः धर्मकेतुर्धर्मरतिः संहर्ता संयमो यमः प्रणतार्तिहरो वायुः सिद्धकार्यो जनेश्वरः नभो विगाहनः सत्यः सवितात्मा मनोहरः हारी हरिर्हरो वायुः ऋतुः कालानलद्युतिः सुखसेव्यो महातेजा जगतामेककारणम् महेन्द्रो विश्रुतस्तोत्रम् स्तुतिहेतुः प्रभाकरः सहस्रकर आयुष्मान् आरोषः सुखदः सुखी व्याधिहा सुखदः सौख्यम् कल्याणः कलताम्बरः आरोग्यकारणम् सिद्धिर्ऋद्धिर्वृद्धिर्बृहस्पतिः हिरण्यरेता आरोग्यम् विद्वान् व्रज्ञो बुधो महान् प्राणवान् ऋतिमान् घर्मो घर्मकर्ता रुचिप्रदः सर्वप्रियः सर्वसः सर्वशत्रुविनाशनः प्रांशुर्विद्योतनोद्योतः सहस्रकिरणकृति केयूरीभूषणोद्भासी भासितो भासनो नलः शरण्यार्तिहरो होता खद्योत्तः खगसत्तमः
सर्वद्योतो भवद्योतः सर्वद्युतिकरो मतः कल्याण कल्याण कर कल्य कल्य कर कविः कल्याण कृत कल्यवपु सर्व कल्याण भाजनम् शांति प्रिय प्रसन्नात्मा प्रशांत प्रशम प्रिय उदार कर्मा सुनय सुर्वाचा वर्चसोज्वल वर्चस्वी वर्चसामीश त्रैलोक्येशो वशानुगः तेजस्वी सुयशावर्ष्मी वर्णाध्यक्षो बलिप्रियः यशस्वी तेजो निलयस्तेजस्वी प्रकृतिस्थितः आकाशगः शीघ्रगतिरा शुगो गतिमान् खगः गोपतिर्ग्रह देवेशो गोमानेक प्रभञ्जनः जनिता प्रजनो जीवो दीपः सर्वप्रकाशकः सर्वसाक्षी योग नित्यो नभस्वान सुरांतकः रक्षोग्नो विघ्न शमनः किरीटी सुमनः प्रियः मरीचिमाली सुमति कृता भिक्य विशेषकः शिष्टाचार शुभाकार स्वचाराचार तत्परः मंदारोमाठरो वेणु क्षुधा पक्ष्मापतिर्गुरुः सुविशिष्टो विशिष्टात्मा विधेयो ज्ञान शोभनः महाश्वेत प्रियो ज्ञेयः सामगो मोक्षदायकः सर्ववेद प्रगीतात्मा सर्ववेदलयो महान् वेद मूर्तिर्चतुर्वेदो वेद भृद्वेद पारगः क्रियावानसितो जिष्णुर्वरीयांशुर्वर प्रदः व्रतचारी व्रतधरो लोकबन्धुरलङ्कृतः अलङ्काराक्षरो वेद्यो विद्यावान्विदिताशयः आकारो भूषणो भूष्यो भूष्णुर्भुवन पूजितः चक्रपाणिध्वजधरः सुरेशो लोकवत्सलः वाग्मी पतिर्महाबाहु प्रकृतिर्विकृतिर्गुणः अन्धकारापः श्रेष्ठो युगावर्तो युगादिकृत अप्रमेयः सदा योगी निरहंकार ईश्वरः शुभप्रदः शुभशास्ता शुभकर्मा शुभप्रदः सत्यवान् श्रुतिमानुच्चैः नकारो वृद्धिदो नलः बलभृद्बलदो बन्धुर्मतिमान् बलिनां वरः अनङ्गो नागराजेन्द्र पद्मयोनिर्गणेश्वरः संवत्सर ऋतुर्नेता कालचक्र प्रवर्तकः पद्मेक्षण पद्मयोनि प्रभावानमर प्रभुः सुमूर्ति सुमति सोमो गोविन्दो जगदादिजः पीतवासा कृष्णवासा दिग्वासास्त्वेन्द्रियातिगः अतीन्द्रियोऽनेकरूपस्कन्द परपुरञ्जयः शक्तिमाञ्जल दृग्भास्वान् मोक्षहेतुरयो निजः सर्वदर्शी जितादर्शो दुःस्वप्नाशुभनाशनः माङ्गल्यकर्ता तरणी वेगवान् कश्मलापहः स्पष्टाक्षरो महामन्त्रो विशाखो यजनप्रियः विश्वकर्मा महाशक्तिर्द्युतिरीशो विहङ्गमः विचक्षणो दक्ष इन्द्र प्रत्युष प्रियदर्शनः अखिन्नो वेद निलयो वेद विद्विदिताशयः प्रभाकरो जितरिपुः सजनोरुणसारथिः कुणाशी सुरतस्कन्दो महितोऽभिमतो गुरुः ग्रहराजो ग्रहपतिर्ग्रह नक्षत्रमण्डलः भास्करः सततानन्दो नन्दनो नरवाहनः मङ्गलोऽथ मङ्गलवान् माङ्गल्यो मङ्गलावहः मङ्गल्यचारु चरितः शीर्णः सर्वव्रतोव्रती चतुर्मुखः पद्ममाली पूतात्मा प्रणतार्तिहा अकिञ्चनः सतामीशो निर्गुणो गुणवाञ्चुचिः सम्पूर्णः पुण्डरीकाक्षो विधेयो योगतत्परः सहस्रांशु क्रतुमति सर्वज्ञः सुमति सुवाक् सुवाहनो माल्यदामा कृताहारो हरिप्रियः ब्रह्मा प्रचेता प्रतितः प्रयतात्मा स्थिरात्मकः शतविन्दुः शतमुखो गरीयाननलप्रभः धीरो महत्तरो विप्रः पुराण पुरुषोत्तमः विद्याराजाधिराजो हि विद्यावान् भूतिदः स्थितः अनिर्देश्य वपुः श्रीमान् विपाप्मा बहुमङ्गलः स्वस्तितः सुरथः स्वर्णो मोक्षदो बलिकेतनः निर्द्वन्द्वो द्वन्द्वः सर्गः सर्वगः सम्प्रकाशकः दयालु सूक्ष्म दीक्षान्ति क्षेमा क्षेम स्थिति प्रियः भूधरो भूपतिर्वक्ता पवित्रात्मा त्रिलोचनः महावराः प्रियकृत् दाता भोक्ता भयप्रदः चक्रवर्ती धृतिकरः सम्पूर्णोऽथ महेश्वरः चतुर्वेदधरो चिन्त्यो विनिन्द्यो विविधाशनः विचित्ररथ एकाकी सप्त सप्तिः परात्परः सर्वोदति स्थितिकर स्थितिस्थेय स्थिति प्रियः निष्कलः पुष्कलो विभुर्वसुमान्वासव प्रियः पशुमान्वासव स्वामी वसुधामा वसुप्रदः बलवान् ज्ञानवांसत्वम् ओङ्कारस्त्रिषु संस्थितः सङ्कल्पयो निर्दिनकृत् भगवान् कारणापहः नीलकण्ठो ध्यानदक्षश्चतुर्वेद प्रियं वदः वषट्कारोद्गात होता स्वाहाकारो हुताहुतिः जनार्दनो जनानन्दो नरो नारायणोऽम्बुदः सन्देहनाशनो वायुर्धन्वी सुरनमस्कृतः विग्रही विमलो विन्दुर्विशोको विमलद्युतिः द्युतिमान्द्योतना विद्युद्विद्यावान्विदितो बली घर्मदोहिमदोहासः कृष्णवर्त्मा सुताजितः सावित्री भावितो राजा विश्वामित्रो घृणिर्विराट् सप्तार्ची सप्त तुरग सप्त लोक नमस्कृतः सम्पूर्णोऽथ जगन्नाथ सुमनाशोभन प्रियः सर्वात्मा सर्वकृत् सृष्टि सप्तिमान् सप्तमी प्रियः सुमेधामेधिको मेध्यो मेधावी मधुसूदनः अङ्गिरः पति कालज्ञो धूमकेतुः सुकेतनः सुखी सुखप्रदः सौख्यम् कामी कान्तिप्रियो मुनिः संतापनः संतपन आतपस्तपसाम्पतिः उमापतिः सहस्रांशु प्रियकारी प्रियङ्करः
प्रीतिर्विमन्यु रम्भोऽथ खञ्जनो जगतां पतिः जगत्पिता प्रीतमनः सर्वखर्वो गुहोचलः सर्वगो जगदानन्दो जगन्नेता सुरारिहा श्रेयः श्रेयस्करो ज्यायान् महानुत्तम उद्भवः उत्तमो मेरुमेयोऽथ धरणो धरणीधरः धराध्यक्षो धर्मराजो धर्मा धर्म प्रवर्तकः रथाध्यक्षो रथगतिस्तरुणस्तनितो नलः उत्तरोऽनुत्तरस्तापि अवाक्पतिरपां पतिः पुण्य संकीर्तनः पुण्यो हेतुर्लोकत्रयाशयः स्वर्भानुर्विगतानन्दो विशिष्टोत्कृष्टकर्मकृत् व्याधि प्रणाशन क्षेम सूर सर्वजितांवरः एकरथो रथाधीश पिता शनैश्चरस्य हि वैवस्वत गुरुर्मृत्युर्धर्म नित्यो महाव्रतः प्रलम्बहारा संचारी प्रद्योतोद्योतितानलः संतापहृत् परो मन्त्रो मन्त्रमूर्तिर्महाबलः श्रेष्ठात्मा सुप्रिय शम्भुर्मरुतामीश्वरेश्वरः संसारगति विच्चेत्ता संसारार्णवतारकः सप्तजिह्वः सहस्राची रत्नगर्भोपराजितः धर्मकेतुरमेयात्मा धर्मा धर्मवरप्रदः लोकसाक्षी लोकगुरुर्लोकेशश्चण्डवाहनः धर्मयूपो यूपवृक्षो धनुष्पाणिर्धनुर्धरः पिनाकधृन्महोत्साहो महामायो महाशनः वीरः शक्तिमतां श्रेष्ठः सर्वशस्त्रभृतांवरः ज्ञानगम्यो दुराराध्यो लोहिताङ्गो विवर्धनः खगोन्धो धर्मदो नित्यो धर्मकृच्चित्रविक्रमः भगवानात्मवान् मन्त्रस्त्रयक्षो नीललोहितः एकोनेकस्त्रयी कालः सविता समितिञ्जयः शार्ङ्गधन्वा नलो भीमः सर्वप्रहरणायुधः सुकर्मा परमेष्ठी च नाकपाली दिविस्थितः वदान्यो वासुकीर्वैद्य आत्रेयोऽथ पराक्रमः द्वापरः परमोदारः परमो ब्रह्मचर्यवान् उदीच्य वेषो मुकुटी पद्महस्तो हिमांशुभृत् सितः प्रसन्नवदनः पद्मोदर निभाननः सायम् दिवा दिव्यवपुरनिर्देश्यो महालयः महारथो महानीश शेष सत्वरजस्तमः धृतातपत्र प्रतिमो विमर्शी निर्णयस्थितः अहिंसकः शुद्धमतिरद्वितीयो विवर्धनः सर्वदोधनदो मोक्षी विहारी बहुदायकः चारुरात्रि हरो नाथो भगवान् सर्वगोव्ययः मनोहर वपुशुभ्र शोभन सुप्रभावनः सुप्रभाव सुप्रताप सुनेत्रो दिग्विदिक्पतिः राज्ञी प्रिय शब्दकरो ग्रहेशस्तिमिरापहः सौहिकेयरिपुर्देवो वरदो वरनायकः चतुर्भुजो महायोगी योगीश्वरपतिस्तथा अनादिरूपो दितिजो रत्नकान्ति प्रभामयः जगत्प्रदीपो विस्तीर्णो महाविस्तीर्णमण्डलः एकचक्ररथस्वर्ण रथस्वर्ण शरीरधृक् निरालम्बो गगनगो धर्मकर्म प्रभावकृत् धर्मात्मा कर्मणां साक्षी प्रत्यक्षः परमेश्वरः मेरुसेवी सुमेधावी मेरुरक्षाकरो महान् आधारभूतो रतिमांस्तथा च धनधान्यकृत् पापसन्तापहर्ता च मनोवाञ्छितदायकः रोगहर्ता राज्यदायी रमणीय गुणोऽनुनी कालत्रयानन्तरूपो मुनिवृन्दनमस्कृतः सन्ध्यारागकरसिद्ध सन्ध्यावन्दनवन्दितः साम्राज्यदान निरतः समाराधनतोषवान् भक्तदुःखक्षयकरो भवसागरतारकः भयापहर्ता भगवान् अप्रमेय पराक्रमः मनुस्वामी मनुपतिर्मान्यो मन्वन्तराधिपः एतत्ते सर्वमाख्यातम् यन्माम् त्वम् परिपृच्छसि नाम्नाम् सहस्रम् सवितुः पाराशर्यो यदाहमे धन्यम् यशस्य मायुष्यम् दुःख दुःस्वप्ननाशनम् बन्धमोक्षकरम् चैव भानोर्नामानुकीर्तनात् यस्त्विदम् शृणुयान्नित्यम् पठेद्वाप्रयतो नरः अक्षयम् सुखमन्नाद्यम् भवेत्तस्योपसाधितम् नृपाग्नीतस्करभयम् व्याधितो न भयम् भवेत् विजयी च भवेन्नित्यम् अक्षयम् परमाप्नुयात् कीर्तिमान् सुभगो विद्वान् सुखी प्रियदर्शनः जीवेद्वर्षशतायुश्च सर्वव्याधिविवर्जितः नानाम् सहस्रमिदम् अंशुमतः पठेद्य प्रातः सुचिर्नियमवान् सुसमृद्धियुक्तः दूरेण तम् परिहरन्ति सदैव रोगाः भूता सुपर्णमिव सर्वमहोरगेन्द्राः इति श्रीभविष्यपुराणे सप्तमकल्पे श्रीभगवत्सूर्यस्य सहस्रनामस्तोत्रम् सम्पूर्णम्।